व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषैरंशुः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। मान्याः समेऽपि संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः विद्वांसः सर्वेपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः एतस्य आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्य व्याख्याने अदुसो मातीति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। यस्तने एमपि अयुक्तः विप्रतिषेधः कथं द्विकारयोगो हि विप्रतिषेधः न चात्र एको द्विकारयुक्तः एचाम् आयादयः ईरितोः प्रगृह्य संज्ञा। अत्र एतस्य व्याख्यानम् अत्र करणीयं वर्तते। यतो हि विप्रतिषेधः प्रायः दृश्यते तथैव व्याख्यानमपि भवति। यत् अन्यत्रान्यत्र लब्धावकाशयोः एकस्मिन् लक्ष्ये युगपत् प्रवृत्तिः विप्रतिषेधः इत्युच्यते। तेन द्विकारयोगः एव विप्रतिषेधः सर्वत्र दृश्यते। विप्रतिषेधे परं कार्यं भवति। एतस्मिन् विषये सर्वे जानन्ति एव। अत्र प्रश्नः भवति न च अत्र एकः द्विकार्ययोगः अर्थात् एकस्मिन् लक्ष्ये कार्यद्वयस्य प्राप्तिर्नास्ति। यतो हि भिन्नं स्वरूपं वर्तते। एचां तत्र आयादयः भवन्ति, ईदूतो तत्र प्रगृह्य संज्ञा भवति। अत्र उद्देश्यमेव भिन्नं भिन्नं वर्तते, कार्यमपि भिन्नं भिन्नं वर्तते। अतः कथं द्विकार्ययोगः स्यात्? फलतः अत्र विप्रतिषेधः एव नास्ति। तर्हि विप्रतिषेधः परशास्त्रं किं वर्तते, पूर्वशास्त्रं किं वर्तते, एतस्य प्रश्न एव नागच्छति। अतः विप्रतिषेधस्य तत्र स्वरूपं नैव तिष्ठति। भाष्यकारः समाधानाति यत् एवं नास्ति। विप्रतिषेधः तावत् द्विकार्ययोगे एव भवति एवं न वर्तते, असंभवोऽपि अस्ति। तो असंभवोऽपि स चात्र अस्ति असंभवः, अर्थात् असंभवोऽपि विप्रतिषेधः भवति, केवलं द्विकार्ययोगः एव न भवति। स च अर्थात् अत्र असंभव नामकः विप्रतिषेधः अत्र वर्तते। कोऽसावत्र असंभवः अर्थात् कथं भूतः अत्र संभवः भवति? एतस्मिन् विषये तत्र भाष्यकारः प्रतिपादयति। प्रगृह्य संज्ञा अभिनिर्वर्तमान आयादीन बाधते। आयादयः अभिनिर्वर्तमानः प्रगृह्य संज्ञायाः निमित्तं विघ्नन्ति। एषः असंभवः सति असंभवे युक्तः विप्रतिषेधः इति तात्पर्यम्। अत्र एवमस्ति यत् प्रगृह्य संज्ञा यदा भवति तदा उत्तमत्वयोः असिद्धत्वात्, उत्तमत्वानाम् असिद्धत्वात् तत्र एतेषां तत्र स्वरूपम् आयाति। फलतः तत्र अयादयः प्राप्नुवन्ति। यथा अमि इत्यत्र तत्र अदे इति भवति। एवं अमु इत्यत्र अदौ इति भवति। तो तस्मिन् समये प्रगृह्य संज्ञायाः स्वरूपम् आगच्छति। तत्र असिद्ध सत्य आयादीनां स्थितिः भवति। तो एवं तत्र प्रगृह्य संज्ञा अभिनिर्वर्तमान आयादीन बाधते, अर्थात् आयादीन प्रबाध्य तत्र उत्तमत्वं भवति। अनन्तरं तत्र प्रगृह्य संज्ञा ईकारस्य अमी ईशा इत्यत्र अमु आसाते इत्यत्र च भवति। एवम् अत्र नियमः।
प्रगृह्य संज्ञायाः निमित्तं निघ्नन्ति आयादयः अभिनिर्वर्तमानाः प्रगृह्य संज्ञायाः निमित्तं निघ्नन्ति प्रगृह्य संज्ञायाः निमित्तं किमस्ति प्रगृह्य संज्ञायाः निमित्तं वर्तते ईत् अदसोमात् मकारात् परस्य ईकारस्य ऊकारस्य स्थितिः यदा भवति तदै प्रगृह्य संज्ञा जायते अतः अत्र प्रगृह्य संज्ञा न भविष्यति एवं अत्र भाष्यकारः प्रतिपादयति अयादयः अभिनिर्वर्तमानाः प्रगृह्य संज्ञायाः निमित्तं प्रगृह्य संज्ञा निमित्तं किं वर्तते तत्र ईकार मकारात् परः ईकारः ऊकारः तं निमित्तं विघ्नन्ति कथं विघ्नन्ति यतो हि तत्र आयादयः सिद्धः भवन्ति तथा आयादः विनिर्वर्तमानः प्रगृह्य संज्ञा निमित्तं निघ्नन्ति एषः असम्भवः तो सति असम्भवे युक्तः विप्रतिषेधः एवं रूपेण विप्रतिषेधस्य असिद्धि भविष्यति अत्रोच्यते अत्र किं भवति भाष्यकारः अत्र कथयति एवमपि अयुक्तः अर्थात् एवं भूतः अपि विप्रतिषेधः न वर्तते सतोर्हि विप्रतिषेधे भवति न च अत्र इत्व उत्ते अस्तः यतो हि यदा तत्र इत्वम् उत्वं वर्तमाने स्यात् तदा विप्रतिषेधः स्यात् यतो हि यदा प्रगृह्य संज्ञा विधायकं सूत्रम अदसोमात् इति प्रवर्तते तदा अदसोसेर्धातु दोमा इति विहितः यत् उत्वं मत्वं यद् वर्तते एवं तत्र एतईत् बहुवचने इति सूत्रेण अत्र ईत्वस्य विधानं भवति मकारस्य विधानं भवति तत्सर्वम् असिद्धं जायते तत्र मकारः एव न भवति तस्मात् परः न च इकारः वर्तते न च ऊकारः वर्तते कथम अत्र तेषां स्थितिः स्यात् यदा अत्र ईत् उत्वे तत् वर्तमाने न स्तः तर्हि कथमत्र विप्रतिषेधः स्यात् इति तत्र विचारः जायते अत्रोच्यते आश्रयात् सिद्धत्वं यथारोरुत्वे आश्रयात् सिद्धत्वं भवति यथा रोरुत्वे आश्रयात् सिद्धो भवति यथा तत्र रुरुत्वे तो अतो रोरप्लुतादप्लुते इति सूत्रेण रु इत्यस्थाने उकारः जायते तो रु इत्यस्य सिद्ध तत्र एवमेव तत्रापि वर्तते यतो हि तस्य सुषोरुः इति यत् सूत्रेण नहीं अतो तत्र सजुषोरु इति सूत्रेण यद् ऋत्वं भवति तो सजुषोरुः इति सूत्रं कीदृशं वर्तते तत्र विचार्यते सजुषोरु इति सूत्रं तत्र तावत् तो सस जुषोरुः इति यत् सूत्रं वर्तते स च तावत् अष्टमाध्यायस्य द्वितीय पादस्य षट्षष्टितमं सूत्रं वर्तते एवं तत्र उत्वविधायकं यत् शास्त्रं भवति तच्च शास्त्रम् अतोरोरः प्लुतादप्लुते इत्येवं यद्वर्तते तच्च शास्त्रं भवति तत्र षष्ठाध्यायस्य यदा षष्ठाध्यायस्य भवति तर्हि अतोरोरप्लुतादप्लुते इति सूत्रदृष्ट्या सजसोरु इति विहितस्य ऋत्वस्य असिद्धत्वात् अत्र उत्तम कथं स्यात् किन्तु तत्र उत्तम भवति अन्यथा सूत्रमेव अनर्थकं स्यात् तो अतोरोरप्लुतादप्लुते इति सूत्रेण यद् रोः स्थाने उत्तम विधीयते तेन ज्ञायते यत् उत्तम प्रति ऋत्वस्य असिद्धत्वं न भवति एवमेव अत्रापि ज्ञातव्यं यतो हि अत्रापि अदसोमात् इति सूत्रेण अदशब्द संबंधिनः मकारात् परस्य ईकारस्य ऊकारस्य
प्रगृह्य संज्ञा अदसोमात् इति सूत्रेण विधीयते। अनेन ज्ञायते यत् तत्र उत तत्र प्रगृह्य संज्ञायाः यन्निमित्तम् आश्रय रूपं वर्तते उत्वम् ईत्वं च मत्वं च तत् असिद्धत्वं न भवति। एवमेव अत्र रुरुत्वे आश्रया सिद्धो भवति इत्यस्य तात्पर्यम्। तत्र प्रश्नः भवति किं पुनः कारणं रुरुत्वे आश्रया सिद्धो भवति न पुनः यत्रैव रुः सिद्ध्यात् तत्रैव उत्तमपि उच्येत। अर्थात किं कारणमस्ति यत् रु स्थाने यदा उत्तम भवति तदा आश्रया सिद्ध यतो हि सः आश्रयः स सिद्धः भवति। किं पुनर्यत्रैव रुः सिद्ध्यात् तत्रैव उत्तमपि उच्येत। अर्थात यस्मिन् विषये रुत्तम सिद्धं भवति तस्मिन् विषये उत्तम उच्येत। तदा उच्यते नैवं शक्यम् असिद्धे हि आद्गुणा प्रसिद्धि असिद्धे हि उत्त्वे आद्गुणस्य अप्रसिद्धि स्यात्। यथा वृक्षोत्र प्लक्षोत्र तो वृक्षोत्र प्लक्षोत्र अत्र किमस्ति अत्र यथा तत्र गुणः भवति तो तत्र आद्गुणः इत्यस्य अप्रसिद्धिः स्यात्। यतो यत्र सिद्धः भवति तत्र गुणस्य सिद्धिः स्यात्। तस्मात् तत्र आश्रया सिद्धत्वम् एषितव्यम्। अर्थात यद उद्देश्यम् आदाय कार्यं विधीयते तद उद्देश्यं तत्कार्यं प्रति सिद्धं भवति एवं रूपेण परिकल्पनीयम्। तो तेन यथा तत्र रु इति उद्देश्य अदसोसेर्दात् दोमः हसि च इति सूत्राभ्यां यत् उत्वं विधीयते तेन ज्ञायते उत्वं प्रति रुत्वस्य असिद्धत्वं न भवति। एवमेव अदसोमाति सूत्रेण अदस् शब्द संबंधिनः ईकारस्य ऊकारस्य तत्र प्रगृह्य संज्ञा विधीयते तेन ज्ञायते यतो हि प्रगृह्य संज्ञाः आश्रयः मात्परः ईकारः ऊकारः भवति अस्माद् हेतोः तयोः असिद्धत्वं न भवति एवं रूपेण ज्ञातव्यं वर्तते। अथवा इत्थम् उच्यते प्रगृह्य संज्ञा वचन सामर्थ्यात् आयादयो न भविष्यन्ति। यदि प्रगृह्य संज्ञा विधानं वर्तते तो प्रगृह्य संज्ञायाः विधानस्य सामर्थ्यात् अन्य चेत् आयादयः स्युः तर्हि अदसोमात् इति सूत्रेण प्रगृह्य संज्ञा विधानं व्यर्थं स्यात्। तादृश वचन सामर्थ्यात् अदसोमात् इति वचन सामर्थ्यात् अत्र आयादयः न भवन्ति। अर्थात् तत्प्रति असिद्धत्वं तेषाम् उत्तमत्वयोः न भवति इति एवं रूपेण व्याख्यानं कर्तुं शक्यते। अत्र प्रश्नः भवति अथवा इति कथनस्य आवश्यकता कथं जाता किं तात्पर्यम्। तदा उच्यते तत्र एवं कथनं वर्तते यथोद्देश्य पक्षाश्रयेण तादृशं व्याख्यानं वयं कर्तुं शक्नुमः इति तात्पर्यम्। तत्र असिद्धात्वादि विषये चेत् तत्र कार्यकालपक्षः स्वीक्रियते तदा काचन हानि नास्ति इति मत्वा अत्र अथवा इति कथनं वर्तते भगवता भाष्यकारस्य। पुनः अपि अथवा इति कथनं वर्तते अथवा योग विभागः करिष्यते। अदसः ईदादयः प्रगृह्य संज्ञा भवन्ति ततः माच्च परे ईदादः प्रगृह्य संज्ञा भवन्ति अदस इत्येव एवं रूपेण तत्र ज्ञापयति। अर्थात अदसोमात् इत्यत्र योग विभागः प्रथमा योग विभागः तत्र अदसः इति किन्तु द्विवचनं प्रगृह्यम् इति सूत्रात् इति सूत्रम् अत्र द्विवचनं विहाय सर्वम् अनुवर्तते। तो अदस् शब्द संबंधिनः ये ईत् ऊत् एत् इति सन्ति तेषां प्रगृह्य संज्ञा भवति। अनन्तरं मात् इति योगः आगच्छति। सः कथयति अदस् शब्द तत्र मात् परे ईदादयः प्रगृह्य संज्ञा भवन्ति चेत् तर्हि अदस् इत्येव। अतः अदस् शब्द संबंधिनः ईकारस्य ऊकारस्य एकारस्य च प्रगृह्य संज्ञा भवति। यतो हि मात् परस्य एकारस्य सर्वथा असंभवत्वं वर्तते इति कृत्वा अदस् शब्द संबंधिनः मात् परस्य मकारात् परस्य केवलम् ईत् ऊत् इत्यनयोरेव प्रगृह्य संज्ञा जायते।
अत्र प्रश्नः भवति अत्र योग विभागः कथं क्रियते उच्यते एको यत्तत् सिद्धे प्रगृह्य कार्यं तदर्थम अपरो यद सिद्धे। तो एकः यत्तत् सिद्धे प्रगृह्य कार्यम् अर्थात यत्र सिद्धं भवति तस्मिन् विषये प्रगृह्य कार्यं स्यात् तदर्थात् तत्र प्रथमः योगः। अपरः यत् असिद्धत्वं वर्तते तस्य वारणा अत्र द्वितीयः योगः क्रियते अर्थात तत्र अदस् इति योगः माति योगः। तत्र प्रश्नः भवति इहापि तर्हि प्राप्नोति अमुया अमुयोः अत्र प्रगृह्य संज्ञा स्यात्। उच्यते किंच स्याद् यत्र प्रगृह्य संज्ञा स्यात्। अत्र चेत् प्रगृह्य संज्ञा स्यात् तर्हि किं भवेत् उच्यते प्रगृह्याश्च प्रकृतिभावः प्रसज्येत् तेन अमुय इति रूपं न स्यात् अमुया इति रूपं न स्यात्। एवं रूपेण कश्चन तत्र आक्षेपः सञ्जातः। भाष्यकारः कथयति नैष दोषः पदान्त प्रकरणे प्रकृतिभावः न चैष पदान्तः। अर्थात यत्र पदान्तत्वेन मात्परः ईकारः भवति ऊकारः भवति तस्यै प्रकृतिभावः भवति। अत्र अमुया अमुय इत्यत्र यः मुघटकः उकारः वर्तते सः पदान्तः नास्ति। समाध्येतुः एतस्य सूत्रस्य प्रवृत्तिरेव न स्यात्। तदा उच्यते एवमपि अमुकेत्र इत्य अत्रापि प्राप्नोति अमुके अत्र भविष्यति। तदा उच्यते द्विवचनम् इति वर्तते अर्थात अत्र द्विवचनत्वं नास्ति बहुवचनत्वं वर्तते अतः अत्र दोषः न स्यात्। पुनः अपि प्रश्नः भवति यदि द्विवचनं वर्तते अमि अत्र न भविष्यति तर्हि किं करणीयं। तदा उच्यते एवं तर्हि एदन्तं निवृत्तम् अर्थात एदन्तस्य अनुवृत्तिरत्र न भवति। एवं रूपेण ज्ञायते तेन अत्र दोषः न भवति। अथवा आहयम् अदसोमात् इति न च इत इत्वे अस्तः नापि मकारः ततः एवं विज्ञास्यामः मार्थादीद्यर्थानाम्। अथवा एवं रूपेण व्याख्यानं क्रियते अदसोमात् न च इत्वे स्तः नापि मकारः। अत्र किमस्ति न च इत्तस्य उत्तस्य अत्र गणना वर्तते नापि मकारस्य वर्तते। तदा एवं तत्र ज्ञानं करणीयं मार्थात् ईदाद्यर्थानाम् अर्थात म इत्यस्य मार्थः एव अस्थानिः म शब्देन उक्तः तेन ईदुदेतर्थश्च स्यात्। तेन मकारात् परः यः ईकारः ऊकारः तस्यैव प्रगृह्य संज्ञा भविष्यति। यत्र ईत्वम् उत्वं नास्ति तत्र प्रगृह्य संज्ञा न भविष्यति। एवं रूपेण व्याख्यानं भाष्यकारः विदधाति। एतस्य समाधानं सम्यक्तया वदति किमुक्तम् अदस ईत्व उत्वे स्वरे बहिष्पद लक्षणे सिद्धे वक्तव्यः प्रगृह्य संज्ञायां च। अत्र भाष्यकारः सम्यक् समाददाति। अत्र अदस शब्द संबंधिने यत् इत्वे भवतः स्वरे बहिष्पद लक्षणे सिद्धे वक्तव्यः। स्वरे बहिष्पद लक्षणे इत्यस्य किं तात्पर्यं स्वरे नाम अचि परे। स्वरे अर्थात अचि परे तत्र बहिष्पद लक्षण अर्थात बहिरंगत्वा तत्र सिद्धत्वं न भवति इत्यर्थः। एव प्रगृह्य संज्ञा विषयेऽपि ते सिद्धाः भवन्ति इति कृत्वा अत्र सिद्धत्वं न तत्र असिद्धत्वं न भवति। फलतः अत्र प्रगृह्य संज्ञा जायते। तत्र प्रश्नः भवति भवतु एवं तु भवितुमर्हति किन्तु तत्र सखि दोषः अर्थात यत्र अकच प्रत्ययः भवति सखि नाम सककारे नाम तत्र अकच प्रत्ययः अत्र भवति तत्र दोषः स्यात्। अर्थात तत्रापि प्रकृतिभावः स्यात्। यथा अमुकेत्र अत्रापि दोषः प्रसज्येत् अर्थात प्रकृतिभावः स्यात्। तेन एकः पदान्तादति सूत्रेण अत्र पररूपं न स्यात्। एवं दोषः भाष्यकारः कथयति अत्र दोषः नास्ति। न वा ग्रहण विशेषण अत्र दोषः न वा एष दोषः। किं कारणं ग्रहण विशेषणत्वात् अत्र दोषः नास्ति। कथम् अत्र ग्रहण विशेषणं भवति। किं ग्रहण विशेषणं वर्तते न माद्ग्रहेणेन ईदाद्यन्तं विशेष्यते। किं तर्हि ईदादयः विशेष्यन्ते ईदादय तत्र ईदाद्यन्तं तत्र माद्ग्रहेणेन न विशेष्यन्ते अपि तु ईदादयः विशेष्यन्ते
मात् परे ये इदादयः। तो मात् परे ये इदादय इत्यस्य किं तात्पर्यम्? मात् परः मात् परः परे ये इदादयः सन्ति तेषां प्रगृह्यसंज्ञा जायते। तेन अत्र ईत् उत् इत्येव प्राप्नुतः एत् इति न तत्र प्राप्तं भवति इति कृत्वा तत्र स्वरूपमेव नास्ति। अमुकेत्र इत्यत्र किमस्ति? अत्र मात् परः तत्र एकारः नास्ति, अतः एतस्य सूत्रस्य प्रवृत्तिर्न जायते। एवं रूपेण एतस्य व्याख्यानम् अत्र कृतं वर्तते। अनन्तरं शे इति सूत्रं वर्तते। शे इति सूत्रस्य कः अर्थः इति तावत् बोद्धव्यः। शे इति सूत्रं यद् वर्तते तस्य अर्थः भवति शे इत्यपि प्रगृह्य संज्ञा स्यात्। अत्र प्रयोगः सिद्धान्तकौमुद्यां तत्र दर्शितः अस्मे इन्द्रा बृहस्पतिः। तो अस्मे इन्द्रा बृहस्पतिः इत्यत्र अस्मत् शब्दात् शे इति प्रत्ययः भवति, तेन शे इति रूपं जायते। अत्र एवं तत्र विचारः। भाष्यकारः अत्र आक्षिपति इह कस्मान्न भवति काशे कुशे वंशे। काश शब्दात् कुश शब्दात् वंश शब्दात् सप्तमी एकवचने काशे कुशे वंशे इत्यत्र शे इत्यकारः वर्तते। तर्हि अत्राव एतेषामपि प्रगृह्यसंज्ञा स्यात्। तो काशे इति कुशे इति वंशे इति एवं रूपेण अत्र प्रगृह्यसंज्ञायां जातायां प्रकृतिभावे सति काशे इति कुशे इति वंशे इति इत्येव स्यात्। काश इति कुश इति वंश इति न स्यात्। तदा उच्यते शे अर्थवत् ग्रहणम्। अर्थात् कुशे काशे वंशे इत्यत्र यः शे वर्तते स अर्थवान् नास्ति, अपि तु अनर्थकः वर्तते। अतः तस्य ग्रहणं न भवति। यतो अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति तत्र परिभाषा वर्तते। अतः अत्र अर्थवतः से शब्दस्य विग्रहणं भवति। काशे कुशे वंशे इत्यत्र शे यतो हि अर्थवान् नास्ति, अतः तस्य ग्रहणं न भवति। एवमपि हरिषे बभ्रुषे इत्यत्र प्राप्नोति। यतो हरिषे इत्यत्र अत्र हरिशब्दात् श प्रत्ययः मत्प्रत्ययः भवति। तस्य सप्तमी एकवचने हरिषे बभ्रुषे इति जायते। अत्र श अर्थवान् वर्तते, अतः तत्रापि तत्र शे इति इत्यत्र स्यात्। तदा उच्यते एवं तर्हि लक्षण प्रतिपदोक्तोः प्रतिपदोक्तस्य ग्रहणम् इति परिभाषा अत्र वर्तते। अत्र हरिषे बभ्रुषे इति शे वर्तते, तत् लक्षणेन वर्तते, प्रतिपदोक्तं नास्ति। प्रतिपदोक्तं कः वर्तते? यः तत्र शे इत्येव प्रत्ययः यत्र सञ्जातः वर्तते, तत्रैव एतस्य सूत्रस्य प्रवृत्तिः भवति। अतएव अत्र लक्षण प्रतिपदोक्तोः प्रतिपदोक्तस्य ग्रहणम् इति परिभाषया हरिषे बभ्रुषे इत्यत्र एतस्य सूत्रस्य प्रवृत्तिर्न जायते। भाष्यकारः द्वितीयं समाधानं ददाति, अथवा पुनरस्तु अर्थवत् ग्रहणे नार्थस्य इत्येव। तत्र उच्यते कथं हरिषे बभ्रुषे इति स्यात्? कः एकः अत्र विभक्त्यर्थेन अर्थवान्, अपरस्तद्धितार्थेन समुदायः अनर्थकः। अर्थात् तत्र काशे कुशे वंशे इत्यत्र विभक्त्यर्थेन अर्थवत्ता वर्तते। हरिषे बभ्रुषे इत्यत्र तद्धितार्थत्वेन अर्थवत्ता वर्तते। किन्तु हरिषे बभ्रुषे यः समुदायः वर्तते तस्मिन् समुदाये शे इति तत्र अर्थवान् नास्ति, अनर्थकः वर्तते। अतः अत्र अनर्थकत्वात् अनयोः प्रवृत्तिर्न भविष्यति। एवं समाधानं भगवता भाष्यकारेण अत्र दत्तं। तेन शे इति अर्थवतः शे इत्यस्यैव ग्रहणं भवति, अनर्थकस्य ग्रहणं न भवति। एवं रूपेण समाधानम् अत्र जातम्। पुनः अत्र प्रश्नः उदेति यत् तत्र अपरं सूत्रं वर्तते, निपात एकाजनाम्। एको निपात आङ्वर्जः प्रगृह्यः स्यात् इति सूत्रार्थः। एतस्य सूत्रस्य विषये तत्र वयं विचारयामः किं भवति। तत्र निपात एकाजनां एको निपात आङ्वर्जः प्रगृह्यः स्यात् इति सूत्रार्थः।
अत्र प्रश्नः एव भवति यत् निपातग्रहणं किमर्थं, निपातग्रहणस्य का आवश्यकता वर्तते। अत्र भाष्यकारः प्रश्नः एव तत्र तादृशं प्रश्नमेव उपस्थापयति यत् निपात इति किमर्थम्। भाष्यकारः तत्र समाधानाति चकारात्र जहारात्र। अत्र चकारात्र जहारात्र इत्यत्र यः अकारः वर्तते, यतो हि क्री धातोः अथ च तत्र ह्री धातोः लिट् लकार प्रथम पुरुषैक वचने चकार जहार इति भवति। अनन्तरम् अत्र इति शब्दः युज्यते सवर्ण दीर्घे कृते सति चकारात्र जहारात्र इति भवति। अत्र यः आकारः वर्तते सः तत्र आकारः वर्तते, तस्य आकारस्यापि अत्र प्रगृह्य संज्ञा स्यात्, यतो हि एकाच् भवति, एकाच्त्वात् अत्र प्रगृह्य संज्ञा स्यात्, स न स्यात्, न भवेत् इति कृत्वा अत्र निपातग्रहणं क्रियते। यदा निपातग्रहणे क्रियते यद्यपि अकारः एकाच् वर्तते, अर्थवान् अपि वर्तते, किन्तु सः निपातसंज्ञकः नास्ति। तस्मात् हेतोः चकार अत्र जहार अत्र इत्यवस्थायाम् अत्र प्रगृह्य संज्ञा न भवति। प्रगृह्य संज्ञा अभावात् अत्र वृद्धिः जायते, तेन चकारात्र जहारात्र इति प्रयोगयोः सिद्धिर्जायते। एवं रूपेण तत्र निपातग्रहणस्य फलं तत्र उक्तं वर्तते। अपरं तत्र अपरः आक्षेपः भवति एकाच् इति किमर्थं, निपातः एकाच् इति वर्तते, एकाच् इति कथं वर्तते। तदा उच्यते प्रेदं ब्रह्म प्रेदं क्षत्रम् एकाच् इत्युच्यमानेऽपि अत्रापि प्राप्नोति एषोऽपि एकाच्। अत्र प्रेदम् इत्यत्र प्रेदं ब्रह्म प्रेदं क्षत्रम्, अत्र प्रेदम् इत्यत्र एकाच् यदा तत्र एकाच् यदा उच्यते तर्हि प्रेदं ब्रह्म प्रेदं क्षत्रम् अत्रापि स्यात्, यतो हि अत्र प्र इति निपात भवति प्रादिगणे पाठात्। तर्हि सन्धौ सति तत्र प्रेदम् इति समुदायस्य, यतो हि एकाच् इत्यस्य तत्र एकाच् इत्यस्य स्वरूपम् अत्यद् वर्तते, तत्र एकाच् ग्रहणं न क्रियते, तो बहुवच् यद् वर्तते प्रेदं ब्रह्म प्रेदं क्षत्र इति समुदायस्य तावत् अत्र प्रगृह्य संज्ञा स्यात्। भाष्यकारः अत्रापि आक्षिपति एकाच् इत्युच्यमाने अत्रापि प्राप्नोति एषोऽपि एकाच्, अर्थात एकाच् इति कथनेपि अत्रापि प्राप्नोति। कुत्र? एषोऽपि, एष अपि अत्रापि प्राप्नोति। कथं प्राप्नोति? एषोऽपि हि एकाच्, एषोऽपि एकाच् इत्यस्य किं तात्पर्यम्? यतो हि अत्र कथम् एकाच् भवति? भाष्यकारः एतस्य समाधानं ददाति। एकाच् इति नायं बहुव्रीहि, एकः अच् यस्मिन् सः अयम् एकाच् इति एकाच्। एवं तत्र बहुव्रीहि नास्ति। अत्र किमस्ति? तत्पुरुष समासः अत्र वर्तते। तत्पुरुषोऽयं समानाधिकरणः, एकश्चासौ अच् इति एकाच्। तो एकाश्चासौ अति एकाच् इत्युक्ते अत्र एकाच्त्वं भवति, यतो हि अत्र एकः अच् वर्तते। कथम एकाच् वर्तते? अत्र एवं उच्यते यत् तत्र
तत्र कथम अत्र स्वरूपं स्यात् समानादि यतोहि तत्पुरुषो समानाधिकरणः एकः अच् इति एकाच् एकाजिति। अत्र एकः अच् यस्मिन् वर्तते एकश्चासो इति एकाच्, तो एक प्र इति एकाच् भवति। तो प्र इदं प्रेदम् अत्रापि यदि गुणः भवति किन्तु अत्र एकास्त्वेन एतस्य ग्रहणं स्यात् तर्हि तत्र प्रकृतिभावः स्यात्। अत्र पुनः प्रश्नः भवति यदि तत्पुरुषः अयं समानाधिकरणः नार्थः एक ग्रहणे, तत्र एक ग्रहणस्य आवश्यकता एव नास्ति। तदा उच्यते पुनः इह कस्मान् न भवति प्रेदं ब्रह्म प्रेदं क्षत्रम् इत्यत्र। तो अजेव यो निपातः इत्येव विज्ञायते, अर्थात् अज रूपः यः निपातः भवति स एव अत्र विज्ञायते। प्र इत्यत्र अज रूपः निपातः नास्ति, अतः अत्र एतत् सूत्रं न प्रवर्तते। तत्र भाष्यकारः कथयति किम् एवं रूपं व्याख्यानं किं स्वीकरणीयं वा, अजेव यो निपातः इत्येवं विज्ञायते, किं वक्तव्यमेतत्। भाष्यकारः समाधाति नहि, तर्हि कथम् अनुच्यमानं गस्यते, कथम अत्र केवलं तत्र यदा नोच्यते तर्हि कथं तत्र एतस्य ज्ञानं स्यात्, कथं बोधः स्यात्। उच्यते सूत्रे तत्र निपात एकाजनांग इत्यत्र अज ग्रहणं वर्तते। तो अज ग्रहण सामर्थ्यात् इत्थं ज्ञायते। यदि हि अच्च अन्यच्च तत्र स्यात् अज ग्रहणम् अनर्थकं स्यात्। अत्र एकाचित्र एकश्चासौ अच् इति एकाच्, एकाच् केवल अज रूपः एव निपातः अत्र गृह्यते। अन्यः तत्र अत्र प्र इत्यत्र किमस्ति, अज रूपः निपातः नास्ति, यतोहि सः समुदायः यः वर्तते तर्हि व्यञ्जन स्वरमादाय वर्तते सः, अतः तत्र अजग्रहण सामर्थ्यात् अत्र न भविष्यति। यदि च अच्च अन्यच्च सर्वस्य ग्रहणं स्यात् तर्हि अजग्रहणमेव अनर्थकं स्यात्। भाष्यकारः एतस्मिन् विषये कथयति यत् अस्ति हि अन्यत् अजग्रहणस्य प्रयोजनं, तत्र अजग्रहणस्य भिन्नं प्रयोजनं भवति। किं वर्तते प्रयोजनम्, अजन्तस्य यथा स्यात् हलन्तस्य मा भूत्, अर्थात् अजन्तस्यैव स्यात्। एतदर्थं तत्र अजन्तशब्दः वर्तते। प्र इति अजन्तशब्दः अस्ति तस्य भवितुमर्हति, यद् हलन्तं वर्तते तत्र न स्यात्। तत्र उच्यते एवं तत्र व्याख्यानस्य नैव दोषः न प्रयोजनम्, अर्थात् न किञ्चित् दोषोऽपि नास्ति किञ्चित् प्रयोजनमपि नास्ति। अतः एतत् न वक्तुं शक्यते। अग्रे तत्र विचारयति एवं कुतः एतद्वयोः परिभाषयोः सावकाशयोः समवस्थितयोः आद्यन्तवदेकस्मिन् येन विधिस्तदन्तस्य इति च इयं परिभाषा भविष्यति आद्यन्तवदेकस्मिन् इति इयं च न भविष्यति येन विधिस्तदन्तस्य। अर्थात् एतस्मिन् सूत्रे तत्र परिभाषा द्वयं तत्र उपतिष्ठति। तत्र एकः परिभाषा सूत्रम् एकं परिभाषासूत्रं वर्तते आद्यन्तवदेकस्मिन्, एकं भवति येन विधिस्तदन्तस्य। अत्र द्वयोः परिभाषयोः सावकाशयोः समवस्थितयोः आद्यन्तवदेकस्मिन् येन विधिस्तदन्त इह परिभाषा भविष्यति। का परिभाषा भविष्यति, आद्यन्तवदेकस्मिन् इति च इयं च न भविष्यति, अर्थात येन विधिस्तदन्तस्य इति परिभाषा अत्र प्रवृत्तिर्न भविष्यति। तो यह एकाकी अच भवति, स एव अत्र गृह्यते। यच्च तत्र व्यञ्जनसहितः अच भवति तस्य ग्रहणं न भवति, एवं एतस्य तात्पर्यम् आगच्छति। तो इत्थं भाष्यकारः एतस्य व्याख्यानं कृतवान्। अग्रे पुनः अपि भाष्यकारः प्रतिपादयति आचार प्रवृत्तिर्ज्ञापयति इयम् इह परिभाषा भविष्यति आद्यन्तवदेकस्मिन् इति इयं न भविष्यति येन विधिस्तदन्तस्य इति यदयम् अनांग इति प्रतिषेधं शास्ति। तात्पर्यं किम्, आद्यन्तवदेकस्मिन् इति परिभाषा अत्र स्यात्, येन विधिस्तदन्तस्य इति परिभाषा न प्रवर्तेत, अत्र किं बीजम्,
तस्य बीजं स्वयमेव आचार्यः स्पष्टयति यत् अनांग इति निषेधः तत्र वर्तते। तत्र न यत्र भवति इव भवति स्वभिन्न स्वसदृशस्य ग्राह्यकं भवति। तत्र एवं अत्र अनांग तत्र आंग कीदृक् वर्तते, अज रूपः वर्तते। तद् भिन्नः यः स्यात् सोऽपि आंग भिन्नः आंग सदृशः अज रूपः एव गृहीतः भवति। अजर समुदाय रूपः एकाच तत्र न गृहीतः भवति। अतएव अत्र एकाच इत्यत्र समासः तत्र तत्पुरुषः समासः अर्थात कर्मधारय समासः वर्तते, न तु बहुव्रीहि समासः। एवं रूपेण भाष्यकारः तत्र व्याख्याति। एतस्मिन् विषये तत्र अपरमपि भगवता भाष्यकारस्य कथनं वर्तते। एवं तर्हि सिद्धे सति यदग्रहणे क्रियमाणे एक ग्रहणं करोति तद् ज्ञापयति आचार्यः अन्यत्र वर्णग्रहणे जातिग्रहणं भवति। अत्र इत्थं विचारे सिद्धं स्यात् तो अजग्रहणे क्रियमाणे पुनः एक ग्रहणस्य प्रयोजनं किं वर्तते। तद् ज्ञापयति आचार्यः अन्यत्र वर्णग्रहणे जातिग्रहणं भवति, अत्र न भवति। प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनम्, एतस्य ज्ञापनस्य प्रयोजनं किमस्ति। तदा उच्यते दम्भेर्हलग्रहणस्य जातिवाचकत्वात् सिद्धम् इति यदुक्तं तदुत्पन्नं भवति। दम्भेर्हलग्रहणस्य जातिवाचकत्वात् सिद्धं तेन तत्र जातित्वात् उभयोर्हलोः ग्रहणं तत्र जायते। एवं रूपेण अत्र विचारं कृतवान् भाष्यकारः। एवं तत्र अन्यत्रापि दृश्यते। यथा तत्र पशुना यजेत, तो पशुना यजेत अत्र संख्यायाः विवक्षायां सिद्धायाम् एक ग्रहणम् अन्यत्र जाति संप्रत्यार्थम् तत्र उक्तम्। एवं रूपेण अत्रापि अच समुदाय ग्रहणस्य या आशंका सा निरस्ता भवति एक ग्रहणेन इति एक ग्रहणस्य तात्पर्यम् आगच्छति। इत्थम् अत्र एवं भूतः विचारः सञ्जातः यत् निपात ग्रहणस्यापि आवश्यकता वर्तते, एकाच ग्रहणस्यापि आवश्यकता वर्तते। एकाच इत्यत्र बहुव्रीहि समासः नास्ति, अपितु अत्र तत्पुरुष समासः अर्थात् कर्मधारय समासः वर्तते। उभयोः अत्र आवश्यकता वर्तते। अत्र च अनांग इति निषेध सामर्थ्यात् अत्र केवलम् अज रूपः यः निपातः स एव गृह्यते। अन्यः कश्चन अज समुदाय रूपः या अजहल समुदाय रूपः यः एकाच तस्य ग्रहणं न भवति। एवं रूपेण प्रतिपादितम्। पुनः अत्र एका शंका जायते, अत्र अनांग इति ग्रहणस्य का आवश्यकता, अनांग इति किमर्थम्। तत्र भाष्यकारः समाधानं वदति आ उदकान्तात् ओदकान्तात्। अत्र आ इति वर्तते, दुस् दुर्वी आंग इत्यत्र आंग इति भवति। तत्र आ इति निपातः अस्रद्वये विद्यते। प्रादिगणे आंग इत्येवं रूपः, चादिगणे अ इत्येवं रूपः। तत्र आंग इति ङकारस्य संज्ञायां सत्यां लोपे च कृते सति तत्र आ एवमेव तत्र उपतिष्ठति। अस्मात् हेतोः आ इति स्वरूपं तस्य आगच्छति। तो कुत्र आ इति रूपस्य निपातस्य प्रयोगः भवति, कुत्र च आंग इति रूपस्य निपातस्य प्रयोगः भवति इतावत् अग्रे भाष्यकारः विचारयति। तो आ उदकान्तात् ओदकान्तात् अत्र आ शब्दः यः वर्तते सः आंग रूपः वर्तते, ईषदर्थे वर्तते। अतः आ उदकान्तात् इत्यत्र आ इति निपातस्य प्रगृह्य संज्ञा न भवति अनांग इति कथनात्। किन्तु यत्र आंग इति रूपेण आ नास्ति तत्र तु प्रगृह्य संज्ञा भवति। अतः भाष्यकारः प्रश्नं पृच्छति इह कस्मान् न भवति आ एवं नुमन्यसे आयं किल तत्। भाष्यकारः सम्यक्तया सरलरीत्या समादधाति।
सानुबंधकस्य इदम आकारस्य ग्रहणम अननुबंधकश्चात्राकार, अर्थात आ उदकांतात् यत्र आंग आ इति यद् रूपं वर्तते तद् रूपं सानुबंधं वर्तते, तत्र सानुबंधकस्य आ इत्यस्य ग्रहणं वर्तते, अर्थात आंग इति रूपस्य निपातस्य ग्रहणं वर्तते। अतः आ इति रूपस्य निपातस्य ग्रहणं वर्तते, अर्थात तस्य प्रगृहीसंज्ञा न भवितुमर्हति। अत्र च आयवनुमन्यसे आयं किल तत् इत्यत्र च अननुबंधकः आकारः वर्तते, अतः तस्य ग्रहणमत्र भवितुमर्हति, अर्थात तस्य प्रगृह्यसंज्ञा भवितुमर्हति। प्रश्नः भवति कथं तत्र क्व पुनरयं सानुबंधकः क्व पुनः अरयं निरनुबंधकः, अर्थात क्व अयम आ आंग रूपेण गृह्यते क्व अयम आ अरूपेण गृह्यते इति तावत् प्रश्नः। भाष्यकारः समादधाति ईषदर्थे क्रियायोगे मर्यादा विधौ च यः एतमातं गीतं विद्यात् वाक्स्मरणयो रंगित, अर्थात यत्र ईषद अर्थे आ भवति क्रियायोगे भवति मर्यादार्थे भवति अविध्यर्थे भवति तत्र आंग इत्यस्य प्रयोगः भवति, अर्थात तत्र यः आंग प्रादिगणे पठितः तस्य ग्रहणं भवति, किन्तु यदा वाक्यार्थे भवति स्मरणार्थे भवति तदा सः चादिगणे पठितः यः आ तस्य ग्रहणं भवति, स च आंग इति रूपः नास्ति अ इति रूपः वर्तते, तस्यैव निपातसंज्ञा भवति इति अनांग ग्रहणस्य फलं जायते। एवं रूपेण सम्यक्तया एतस्य समाधानं भगवता भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं भवति ओत इति सूत्रम्। प्रश्नः भवति किम् उदाहरणम् एतस्य भवति, यद्यपि यतोहि एतस्य सूत्रस्य अर्थः तत्र सिद्धान्तकौमुद्यादौ दत्तः वर्तते, ओदन्तो निपातः प्रगृह्यः स्यात्, ओदन्तस्य निपातस्य प्रगृह्यसंज्ञा भवति। किम् उदाहरणम् एतस्य सूत्रस्य वर्तते, आहो इति उताहो इति। आहो इत्यत्र ओकारः वर्तते, उताहो इत्यत्र ओकारः वर्तते, अनयोः तत्र प्रगृह्यसंज्ञा भवति एतद् सूत्रेण। भाष्यकारः कथयति नैतदस्ति प्रयोजनम्, एतत् प्रयोजनं न भवति। कथं, यतोहि आहु इत्यत्र आहु यत् वर्तते उताहो या वर्तते एतौ निपातसंज्ञकौ न भवतः। कथं, यतोहि तत्र अयं शब्दः निपातः नास्ति, निपातसमाहारोऽयम् आहुः आहो इति, उत आहु उताहो इति। तो निपातः तो उत तत्र आह इत्यपि निपातः उ इति निपातः, गुणे सति आहु इति भवति। एवं उतिति निपातः आह इति निपातः उ इति निपातः, अनयोः तत्र सन्धौ सति उताहो इति भवति। अतः अयं निपात एव नास्ति, तर्हि कथं स्यात्? अथवा अत्र निपात एकाजनांग इति सूत्रेण सिद्धिः स्यात्, ओत् इति सूत्रस्य आवश्यकता एव नास्ति। तर्हि किं करणीयम्? एवं तर्हि एक निपाता इमे, एक निपातः अत्र गृह्णीयः, अर्थात आहो इति उताहो इति एक निपातः अत्र गृहीता भवति। कुत्र पाठः वर्तते? तो चादिषु अनयोः तत्र आहु उताहो इत्यनयोः पाठः वर्तते, तस्यैव अत्र ग्रहणं भवति। अतः अयं निपातः यः आहो रूपः उताहो रूपः सः निपात समुदायः नास्ति, अपितु निपातः एव, यतोहि तत्र चादिगणे एतेषु अनयोः तादृशः पाठः वर्तते इति समाधानं जातम्। अन्यत् समाधानं भगवान् भाष्यकारः तत्र अथवा इति रीत्या विदधाति। अथवा अत्र अनांग इति प्रच्छेद विषये प्रगीय संज्ञार्थम् एतत् सूत्रं वर्तते। तत् अथवा प्रसिद्धार्थः अयम् आरम्भः। प्रसिद्धार्थः अयम् आरम्भः इत्यस्य किं तात्पर्यम्? यत्र प्रतिषेधः भवति तत्र प्रतिषेधः न स्यात्
तदर्थम अयम आरंभः वर्तते। यतो हि अनाङ् इति प्रतिषेधः वर्तते तर्हि तेन तत्र अत्र तस्य प्रतिप्रसवम् अत्र वेदधाति। अत्र एवमस्ति ओषु यातं मरुतः ओषु यातं बृहति च शकरी ओचित सखायं सख्या विवृत्त्याम् इति अत्र स्वरूपं वर्तते। अत्र आ इति ओ इत्यत्र अंतर्भावात् भवति आंग इति, अतः अनांग इति प्रतिषेधः तत्र प्राप्नुयात्। तत्र अनांग इति निषेधः सत्वात् प्रगृह्य संज्ञा न स्यात्। यतो हि तत्र आंग सदृशस्य उकारस्य आंगस्य एकादेशः आदिवद्भात् उकारमेव गृह्यते इति एवं रूपेण तत्र प्रगृह्य संज्ञा भवितुमर्हति। एवं ओ आयातम् इत्यपि तथा स्यात्। एतदर्थम् अत्र एतस्य प्रतिषिद्धार्थः अयम् आरम्भः भवति इति अत्र ओ इत्यस्य सत्वात् तत्र एतत् सूत्रं प्रवर्तते। एवं रूपेण तथा उक्तं वर्तते। अग्रे भाष्यकारः चिन्तयति ओतश्च्वी प्रतिषेधः ओदन्तो निपातः इत्यत्र च्यन्तस्य प्रतिषेधो वर्तते। कुत्र एवं च्यन्त शब्दः दृश्यते यथा अधः शब्दः न अधः अनदः अनदः अधः अभवत् इति अदो भवत् एवं तिरो भवत्। अत्रापि तत्र ओदन्तो निपातः यत्र च्यन्त भवति तस्य अत्र ओ भवति निपातः भवत्येव, अतः अत्रापि तस्य प्रतिषेधार्थः प्रतिषेधः कथनीयः। भाष्यकारः कथयति तत्र न वक्तव्यः प्रतिषेधः। कथं? तत्र परिभाषा वर्तते लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणे। अत्र अदो भवति इत्यत्र यः ओकारः तिरो भवति यः ओकारः सः लाक्षणिकः न तु प्रतिपदोक्तः वर्तते। अतः लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणमिति परिभाषया ओत् इति सूत्रस्य प्रवृत्तिरेव न स्यात्। एवमेव तत्र अगौ गौ संपद्यते गो अभवत् अत्रापि प्राप्नोति तदा उच्यते अत्रापि दोषः नास्ति। कथम् अत्र दोषः नास्ति? यतो हि अत्र अपरा परिभाषा आगच्छति गौणमुख्योर्मुख्ये कार्यसम्प्रत्ययः। अतएव तत्र गौणमुख्यो मुख्य कार्यसम्प्रत्ययः इत्यस्य सत्वात् अत्र गो घटकः यः ओकारः सः गौणः वर्तते, मुख्यः नास्ति, अतः अत्र प्रवृत्तिर्न जायते। यतो हि अत्र गमधातोः डो प्रत्यय कृते साक्षात् यद्यपि ओकारः नास्ति लाक्षणिकः नास्ति तथापि अत्र गौणः भवति। गौणमुख्यो मुख्य कार्यसम्प्रत्ययः इति परिभाषा सत्वात् प्रवृत्तिर्न भवति। किमत्र प्रमाणं वर्तते? तत्र उच्यते तत्र गौरनुबन्ध्यो जो अग्निशोमीयाः इति वाक्यं वर्तते। अत्र गौ इति पदेन वाहिकस्य ग्रहणं न भवति, गौर् इत्यस्यैव ग्रहणं भवति। समाद्धेतोः तत्र अयं विचारः आगच्छति। तत्र कथं तर्हि वाहिके वृद्ध्यात्वे गौस्तिष्ठति गामानय अत्र सूत्राणां प्रवृत्तिः कथं भवति? गौणे कथं शास्त्रं प्रवर्तते? तदा उच्यते अर्थाश्रये एतद्भवति। अर्थात् यत्र अर्थस्य आश्रयणं तत्र भवितुमर्हति, यत्र च शब्दस्य आश्रयणं तत्र न भवितुमर्हति। अत्र निपाते तत्र ओत् इति सूत्रे ओदन्तो निपात इति शब्दस्य ग्रहणं वर्तते, अत्र तु अर्थस्य ग्रहणं वर्तते। तो अर्थाश्रयम् आदाय तत्र गौः इत्यत्र वृद्धिः भवति, गाम् इत्यत्र आत्वं भवति, किन्तु यत्र शब्दाश्रयः भवति तत्र न भवति। अत्र यदि शब्दाश्रयं शब्दमात्रे तद्भवति, तो शब्दाश्रये च वृद्ध्यात्वे, तो शब्दमादाय एव तत्र सकार्यस्य प्रवृत्तिः भवति। एवं भूयान् विचारः अत्र एतस्य विषये सञ्जातः। अग्रे सूत्रं भवति ऊयः ऊ इति। तो अनयोः विचारः तत्र आगामिनि समये वयं करिष्यामः। अद्य अत्रैव विरम्यते। जयतु संस्कृतं, जयतु भारतम्।